श्रीसूर्यस्तोत्रम् ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम् ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्यु जरा व्याधि संसार भयनाशनः ब्रह्मस्वरूपोदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयी मूर्तिदिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः अण्डयोने कर्मसाक्षिन्नादित्याय नमो नमः कमलासन देवेश कर्मसाक्षी नमो नमः धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः सकलेशाय सूर्याय सर्वज्ञाय नमो नमः शयापस्मारगुलमादिव्याधिहन्त्रे नमो नमः सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं श्रीसूर्यकवचम् साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपोऽभवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाकृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षे सुविनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम् सूर्यो व्यान्नयद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनम् त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोर्जपत्रे समालिख्य गुरोचना गुरुकुमकुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमद्यगम कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम् कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्
अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्याथर्वशीर्षं हरिः ओम्। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्निनारायणयुक्तं बीजं हृल्लेखा शक्तिः वियदादिसर्गसंयुक्तं कीलकं चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वार्थिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तक्षुषश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याज्ञः पर्जन्योन्नमात्मा नमस्त आदित्य त्वमेव प्रत्यक्षं कर्मकर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते आदित्याद् ज्योतिर्जायते आदित्याद् व्योमदिशो जायन्ते आदित्याद् देवा जायन्ते आदित्याद् वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति आसावादित्यो ब्रह्म आदित्योऽन्तः करणमनोबुद्धिचित्ताहङ्काराः आदित्यो वैव्यानः समानो दानोपानः प्राणः आदित्यो वै श्रोत्रत्वक्चक्षुरघ्राणाः आदित्यो वै वाक्पाणिपादपायूपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमन विसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानानमय आदित्यः। मिन्नमो मित्राय भानवे मृत्योर्मापाहि प्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतो सर्वतातिं सविता नो रसातां दीर्घमायुः। ओम इत्येकाक्षरं ब्रह्म गृणीरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधि भयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभ्यक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत संभाषणात् पूतो भवति। मध्याह्ने सूराभिमुखः पठेत् सद्योत्पन्न पंचमहापापात् प्रमुच्यते। शेषां सावित्रीं विद्यां न किंचिदपि न कस्मैचित् प्रशंसयेत् य एतां महाभागः प्रातः पठति स भाग्यवान् जायते। पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति य एवं वेद। ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करं आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं
मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्यु जरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूपोदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयी मूर्तिदिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः। अण्डयोने कर्म साक्षिन्नादित्याय नमो नमः। कमलासन देवेश कर्म साक्षी नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मार गुलमादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिव प्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं श्रीसूर्यकवचम्। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम्। यज्ञात्वा मन्त्रवित सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपोऽभवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाकृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षे सुविनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यान्नयद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्नि समायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनं। त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि। भोर्जपत्रे समालिख्य गुरोचना गुरुकुम्कुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमद्यगम कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम् सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्याथर्वशीर्षं हरिः ॐ। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्निनारायणयुक्तं बीजं हृल्लेखा शक्तिः
वियदादिसर्गसंयुक्तं कीलकम् चतुर्विध पुरुषार्थ सिद्ध्यर्थे विनियोगः षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुज संस्थितं सप्ताश्वार्थिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्थश्चुषश्च सूर्याद्वै खलु इमानि भूतानि जायन्ते। सूर्याज्ञः पर्जन्योन्नमात्मा नमस्त आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षम् अथर्वासि त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते आदित्याद् ज्योतिर्जायते आदित्याद् व्योमदिशो जायन्ते आदित्याद्देवा जायन्ते आदित्याद् वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति आसावादित्यो ब्रह्म आदित्योऽन्तः करणमनोबुद्धिचित्ताहङ्काराः आदित्यो वैव्यानः समानो दानोपानः प्राणः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायूपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमन विसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानानमय आदित्यः मिन्नमो मित्राय भानवे मृत्योर्मापाहि प्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतो सर्वतातिं सविता नो रसातां दीर्घमायुः। ओम इत्येकाक्षरं ब्रह्म गृणीरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधि भयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभ्यक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत संभाषणात् पूतो भवति। मध्याह्ने सूराभिमुखः पठेत् सद्योत्पन्न पंचमहापापात् प्रमुच्यते। शेषां सावित्रीं विद्यां न किंचिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति य एवं वेद। ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभं। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतो मुखः जन्म मृत्यु जरा व्याधि
संसारभयनाशनः ब्रह्मस्वरूपोदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयी मूर्तिदिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः अण्डयोने कर्मसाक्षिन्नादित्याय नमो नमः कमलासन देवेश कर्मसाक्षी नमो नमः धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः सकलेशाय सूर्याय सर्वज्ञाय नमो नमः शयापस्मारगुलमादिव्याधिहन्त्रे नमो नमः सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं श्रीसूर्यकवचम् साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपोऽभवत् पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाकृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम् सूर्यो व्यान्नयद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम् अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामन्त्रः श्रीसूर्यस्प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छचिन्तामणिः स्मृतः शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभं श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनं त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात् भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि भोर्जपत्रे समालिख्य गुरोचन गुरुकुमकुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमद्यगम कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधं कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि श्रीसूर्याथर्वशीर्षं हरिः ओम् अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्निनारायणयुक्तं बीजं हृल्लेखाशक्तिः वेदादिसर्गसंयुक्तं कीलकं चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वार्थिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं य एवं वेद स वै ब्राह्मणः
ॐ भूर्भुवः सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तक्षुषश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याज्ञः पर्जन्योन्नमात्मा नमस्त आदित्य त्वमेव प्रत्यक्षं कर्म कर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि त्वमेव प्रत्यक्षं मृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षम् अथर्वासि त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते आदित्याद् ज्योतिर्जायते आदित्याद् व्योमदिशो जायन्ते आदित्याद् देवा जायन्ते आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति आसावादित्यो ब्रह्म आदित्योऽन्तः करणमनोबुद्धिचित्ताहङ्काराः आदित्यो वैव्यानः समानो दानोपानः प्राणः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायूपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमन विसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानानमय आदित्यः। मिन्नमो मित्राय भानवे मृत्योर्मापाहि प्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रसातां दीर्घमायुः। ॐ इत्येकाक्षरं ब्रह्म गृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधि भयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभ्यक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत संभाषणात् पूतो भवति। मध्याह्ने सूराभिमुखः पठेत् सद्योत्पन्न पंचमहापापात् प्रमुच्यते। शेषां सावित्रीं विद्यां न किञ्चिदपि न कस्मैचित् प्रशंसयेत्। य एतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति य एवं वेद। ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्यु जरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूपोदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयी मूर्तिदिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः। अण्डयोने कर्म साक्षिन्नादित्याय नमो नमः।
कमलासन देवेश कर्म साक्षी नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। शयापस्मार गुलमादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिव प्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं श्रीसूर्यकवचम्। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपोऽभवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाकृतः श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षे सुविनियोगः प्रकीर्तितः प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यान्नयद्वन्द्वमादित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्प्रकीर्तितः गुह्याद्गुह्यतरो मन्त्रो वाञ्छचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमन महाव्याधिविनाशनम्। त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत् बहुना किमिहोक्तेन यद्यन मनसि वर्तते ततत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः दूरादेव पलायन्ते तस्य संकीर्तनादपि। भोर्जपत्रे समालिख्य गुरोचना गुरुकुम्कुमैः रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः धारयेत् साधकः श्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमद्यगम कृत्वा धारयेत् दक्षिणे करे शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमं सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्याथर्वशीर्षं हरिः ॐ। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः आदित्यो देवता हंसः सोऽहमग्निनारायणयुक्तं बीजं हृल्लेखाशक्तिः वियदादिसर्गसंयुक्तं कीलकं चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं सप्ताश्वार्थिनं हिरण्यवर्णं चतुर्भुजं पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः सुवः ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तच्छुषश्च सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याज्ञः पर्जन्योन्नमात्मा नमस्त आदित्य त्वमेव प्रत्यक्षं कर्मकर्तासि त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं विष्णुरसि त्वमेव प्रत्यक्षं रुद्रोऽसि
त्वमेव प्रत्यक्षमृगसि त्वमेव प्रत्यक्षं यजुरसि त्वमेव प्रत्यक्षं सामासि त्वमेव प्रत्यक्षमथर्वासि त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते आदित्याद् भूमिर्जायते आदित्यादापो जायन्ते आदित्याद् ज्योतिर्जायते आदित्याद् व्योमदिशो जायन्ते आदित्याद् देवा जायन्ते आदित्याद् वेदा जायन्ते आदित्यो वा एष एतन्मण्डलं तपति आसावादित्यो ब्रह्म आदित्योऽन्तः करणमनोबुद्धिचित्ताहङ्काराः आदित्यो वैव्यानः समानो दानोपानः प्राणः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायूपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमन विसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानानमय आदित्यः मिन्नमो मित्राय भानवे मृत्योर्मापाहि प्राजिष्णवे विश्वहेतवे नमः। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च। चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात्। सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रसातां दीर्घमायुः। ओम इत्येकाक्षरं ब्रह्म गृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति। सूर्याभिमुखो जप्त्वा महाव्याधि भयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभ्यक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत संभाषणात् पूतो भवति। मध्याह्ने सूराभिमुखः पठेत् सद्योत्पन्न पंचमहापापात् प्रमुच्यते। शेषां सावित्रीं विद्यां न किंचिदपि न कस्मैचित् प्रशंसयेत् य एतां महाभागः प्रातः पठति स भाग्यवान् जायते। पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति। यो हस्तादित्ये जपति स महामृत्युं तरति य एवं वेद। ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं। कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्यु जरा व्याधि संसार भयनाशनः। ब्रह्मस्वरूपोदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयी मूर्तिदिवाकरः। एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः। पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः। अण्डयोने कर्मसाक्षिन्नादित्याय नमो नमः। कमलासन देवेश कर्मसाक्षी नमो नमः। धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः। सकलेशाय सूर्याय सर्वज्ञाय नमो नमः। क्षयापस्मारगुलमादिव्याधिहन्त्रे नमो नमः। सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिव प्रोक्तं सर्वसिद्धिकरं परं।
सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं श्रीसूर्यकवचम्। साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं। त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं। यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं। यद्धृत्वा च महादेवो गणानामधिपोऽभवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाकृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यान्नयद्वन्द्वमादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनम्। कुष्ठादिरोगशमन महाव्याधिविनाशनम्। त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन मनसि वर्तते। ततत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य संकीर्तनादपि। भोर्जपत्रे समालिख्य गुरोचना गुरुकुम्कुमैः। रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमद्यगं कृत्वा धारयेत् दक्षिणे करे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्याथर्वशीर्षम्। हरिः ॐ। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः। आदित्यो देवता हंसः। सोऽहमग्निनारायणयुक्तं बीजं। हृल्लेखाशक्तिः वियदादिसर्गसंयुक्तं कीलकम्। चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितम्। सप्ताश्वारथिनं हिरण्यवर्णं चतुर्भुजं। पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः सुवः। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्थश्चुषश्च। सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याज्ञः पर्जन्योन्नमात्मा नमस्त आदित्य। त्वमेव प्रत्यक्षं कर्मकर्तासि। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं विष्णुरसि। त्वमेव प्रत्यक्षं रुद्रोऽसि। त्वमेव प्रत्यक्षं मृगसि। त्वमेव प्रत्यक्षं यजुरसि। त्वमेव प्रत्यक्षं सामासि। त्वमेव प्रत्यक्षमथर्वासि। त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते। आदित्याद् भूमिर्जायते। आदित्यादापो जायन्ते। आदित्याद् ज्योतिर्जायते। आदित्याद् व्योमदिशो जायन्ते। आदित्याद् देवा जायन्ते। आदित्याद् वेदा जायन्ते।
आदित्यो वा एष एतन्मण्डलमतपति आसावादित्यो ब्रह्म आदित्योऽन्तः करणमनोबुद्धिचित्ताहङ्काराः आदित्यो वैव्यानः समानो दानोपानः प्राणः आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः आदित्यो वै वाक्पाणिपादपायूपस्थाः आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमन विसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानानमय आदित्यः मिन्नमो मित्राय भानवे मृत्योर्मापाहि प्राजिष्णवे विश्वहेतवे नमः सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात् सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतु सर्वतातिं सविता नो रसातां दीर्घमायुः ओम इत्येकाक्षरं ब्रह्म गृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति सूर्याभिमुखो जप्त्वा महाव्याधि भयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभ्यक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत संभाषणात् पूतो भवति मध्याह्ने सूराभिमुखः पठेत् सद्योत्पन्न पंचमहापापात् प्रमुच्यते शेषां सावित्रीं विद्यां न किंचिदपि न कस्मैचित् प्रशंसयेत् य एतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति यो हस्तादित्ये जपति स महामृत्युं तरति य एवं वेद ध्यायेत् सूर्यमनन्तशक्तिकिरणं तेजोमयं भास्वरं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभं ब्रह्मा विष्णुश्च रुद्रश्च ईश्वरश्च सदाशिवः पञ्चब्रह्ममयाकाराः येन जाता नमामि तं कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्यु जरा व्याधि संसार भयनाशनः ब्रह्मस्वरूपोदये मध्याह्ने तु सदाशिवः अस्तकाले स्वयं विष्णुस्त्रयी मूर्तिदिवाकरः एकचक्रो रथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परञ्ज्योतिः परेशाय नमो नमः अण्डयोने कर्मसाक्षिन्नादित्याय नमो नमः कमलासन देवेश कर्मसाक्षी नमो नमः धर्ममूर्ते दयामूर्ते तत्त्वमूर्ते नमो नमः सकलेशाय सूर्याय सर्वज्ञाय नमो नमः शयापस्मारगुलमादिव्याधिहन्त्रे नमो नमः सर्वज्वरहरं चैव सर्वरोगनिवारणं स्तोत्रमेतच्छिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकं श्रीसूर्यकवचम् साम्ब साम्ब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतं यज्ञात्वा मन्त्रवित् सम्यक् फलं प्राप्नोति निश्चितं यद्धृत्वा च महादेवो गणानामधिपोऽभवत्
पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्चर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोनुष्टुबुधाकृतः। श्रीसूर्यो देवता चात्र सर्वदेव नमस्कृतः। यश आरोग्यमोक्षेषु विनियोगः प्रकीर्तितः। प्रणवो मे शिरः पातु घृणिर्मे पातु बालकम्। सूर्यो व्यान्नयद्वन्द्वमादित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरी। चन्द्रबिम्बं विंशदाद्यं पातु मे गुह्यदेशकम्। अक्षरोऽसौ महामन्त्रः सर्वतन्त्रेषु गोपितः। शिवो वह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्प्रकीर्तितः। गुह्याद्गुह्यतरो मन्त्रो वाञ्छचिन्तामणिः स्मृतः। शीर्षादिपादपर्यन्तं सदा पातु मनुत्तमः। इति ते कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीप्रदं कान्तिदं नित्यं धनारोग्यविवर्धनम्। कुष्ठादिरोगशमन महाव्याधिविनाशनम्। त्रिसन्ध्यं यः पठे नित्यमरोगे बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन मनसि वर्तते। ततत सर्वं भवेत् तस्य कवचस्य च धारणात्। भूतप्रेतपिशाचास्त्र यक्षगन्धर्वराक्षसाः ब्रह्मराक्षसवेताला न द्रष्टुमपि तं शमाः। दूरादेव पलायन्ते तस्य संकीर्तनादपि। भोर्जपत्रे समालिख्य गुरोचन गुरुकुम्कुमैः। रविवारे च संक्रान्त्यां सप्तम्यां च विशेषतः। धारयेत् साधकश्रेष्ठः श्रीसूर्यस्य प्रियो भवेत्। त्रिलोहमद्यगम कृत्वा धारयेत् दक्षिणे करे। शिखायामथवा कण्ठे सोऽपि सूर्यो न संशयः। इति ते कथितं साम्ब त्रैलोक्यमङ्गलाभिधम्। कवचं दुर्लभं लोके तव स्नेहात् प्रकाशितम्। अज्ञात्वा कवचं दिव्यं यो जपेत् सूर्यमुत्तमम्। सिद्धिर्न जायते तस्य कल्पकोटिशतैरपि। श्रीसूर्याथर्वशीर्षम्। हरिः ओम्। अथ सूर्याथर्वाङ्गिरसं व्याख्यास्यामः। ब्रह्मा ऋषिः गायत्री छन्दः। आदित्यो देवता हंसः। सोऽहमग्निनारायणयुक्तं बीजं। हृल्लेखा शक्तिः। वेदादिसर्गसंयुक्तं कीलकम्। चतुर्विधपुरुषार्थसिद्ध्यर्थे विनियोगः। षट्स्वरारूढेन बीजेन षडङ्गं रक्ताम्बुजसंस्थितं। सप्ताश्वार्थिनं हिरण्यवर्णं चतुर्भुजं। पद्मद्वयाभयवरदहस्तं कालचक्रप्रणेतारं श्रीसूर्यनारायणं। य एवं वेद स वै ब्राह्मणः। ॐ भूर्भुवः सुवः। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सूर्य आत्मा जगतस्तच्छुषश्च। सूर्याद्वै खल्विमानि भूतानि जायन्ते। सूर्याज्ञः पर्जन्योन्नमात्मा नमस्त आदित्य। त्वमेव प्रत्यक्षं कर्म कर्तासि। त्वमेव प्रत्यक्षं ब्रह्मासि। त्वमेव प्रत्यक्षं विष्णुरसि। त्वमेव प्रत्यक्षं रुद्रोऽसि। त्वमेव प्रत्यक्षं मृगसि। त्वमेव प्रत्यक्षं यजुरसि। त्वमेव प्रत्यक्षं सामासि। त्वमेव प्रत्यक्षमथर्वासि। त्वमेव सर्वं छन्दोसि। आदित्याद्वायुर्जायते। आदित्याद् भूमिर्जायते। आदित्यादापो जायन्ते। आदित्याद् ज्योतिर्जायते। आदित्याद् व्योमदिशो जायन्ते। आदित्याद् देवा जायन्ते। आदित्याद् वेदा जायन्ते। आदित्यो वा एष एतन्मण्डलं तपति। आसावादित्यो ब्रह्म। आदित्योऽन्तः करणमनोबुद्धिचित्ताहङ्काराः। आदित्यो वैव्यानः। समानो दानोपानः प्राणः। आदित्यो वै श्रोत्रत्वक्चक्षुरसनघ्राणाः। आदित्यो वै वाक्पाणिपादपायूपस्थाः।
आदित्यो वै शब्दस्पर्शरूपरसगन्धाः आदित्यो वै वचनादानागमन विसर्गानन्दाः आनन्दमयो ज्ञानमयो विज्ञानानमय आदित्यः मिन्नमो मित्राय भानवे मृत्योर्मापाहि प्राजिष्णवे विश्वहेतवे नमः सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु सूर्ये लयं प्राप्नुवन्ति यः सूर्यः सोऽहमेव च चक्षुर्नो देवः सविता चक्षुर्न उत पर्वतः चक्षुर्धाता दधातु नः आदित्याय विद्महे सहस्रकिरणाय धीमहि तन्नः सूर्यः प्रचोदयात् सविता पश्चात्तात् सविता पुरस्तात् सवितोत्तरात्तात् सविता धरात्तात् सविता नः सुवतो सर्वतातिं सविता नो रसातां दीर्घमायुः ओम इत्येकाक्षरं ब्रह्म गृणिरिति द्वे अक्षरे सूर्य इत्यक्षरद्वयम् आदित्य इति त्रीण्यक्षराणि एतस्यैव सूर्यस्याष्टाक्षरो मनुः यः सदा हर जपति स वै ब्राह्मणो भवति स वै ब्राह्मणो भवति सूर्याभिमुखो जप्त्वा महाव्याधि भयात् प्रमुच्यते अलक्ष्मीर्नश्यति अभ्यक्ष भक्षणात् पूतो भवति अगम्यागमनात् पूतो भवति पतित संभाषणात् पूतो भवति असत संभाषणात् पूतो भवति मध्याह्ने सूराभिमुखः पठेत् सद्योत्पन्न पंचमहापापात् प्रमुच्यते शेषां सावित्रीं विद्यां न किंचिदपि न कस्मैचित् प्रशंसयेत् य एतां महाभागः प्रातः पठति स भाग्यवान् जायते पशून् विन्दति वेदार्थं लभते त्रिकालमेतज्जप्त्वा क्रतुशतफलमवाप्नोति यो हस्तादित्ये जपति स महामृत्युं तरति य एवं वेद।